गजकर्णो लंबोदरस्य विकटो विघ्नराजो गणाधिपतिः धूमकेतुः बालचंद्र गजाननः अतः श्रीमन्मः भूगणपते नमः आवायामि स्वगणपते नमः आवायामि भूर्वस्वगणपते नमः आवायामि अतः गणेने नमः अतः धूपमाग्रापयामि अतः हरिद्रे रंजिते देवी सौभाग्यदायिने हरिद्र प्रदानंत प्रवेशे गणपते नमः वस्त्राणि वासं प्रवृत्तः अतः कार्पोलिक वस्त्रं समर्पयामि महागणपते नमः कार्पोलिक वस्त्रं समर्पयामि वस्ता उच्यते वनस्पतिर्गण्डोदर उत्तमग्रहं सर्वदेवानां धूपोऽयं धूपं समर्पयामि स्थापित दीपं दर्शयामि कर्जूरफलनैवेद्यं च समर्पयामि सुमकाय नमः गजकर्णाय नमः लंबोदराय नमः विकटाय नमः विघ्नराजाय नमः धूमकेतवे नमः